നമസ്തേ പ്രിയ പ്രേക്ഷകാः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी वयनाड मण्डले कल्लाडि तुरङ्गनिर्माण मार्गे सञ्जाते भूस्खलने 5 जनाः मृताः 7 जनाः तिरोभूताश्च अभवन् 9 जनाः व्रणिताः सन्तः आतुरालये प्रविष्टाः सन्ति तिरोभूतानां जनानां दर्शनार्थं यज्ञं रक्षपुरुषसेना करोति तुरङ्गनिर्माणे व्यापृताः कर्मकराः एव अपघाते पतिताः सन्ति सम्भवस्थले च रक्षाप्रवर्तनानि पुरोगच्छन्ति स्थले वर्तमानं मृत्पादं निष्कास्य रथ्यागतागतं सुगमं कर्तुं यज्ञः एव करोति अतः परं मृतानां प्रेतपरिशोधनक्रियाः सत्वररूपेण कर्तुं वैतिरी तालूक् आतुरालये सज्जीकरणं कृतम् अस्ति इति स्वास्थ्यमन्त्री श्री के मुरलीधरन् महोदयः प्रास्थौत् मंगलवारे प्रभाते 10.30 निमेषे एव भूस्खलनम् अजायत कर्मकरान् आनीय प्रेक्षमाणं बस् यानम् अपि मृतः अन्ते एव वर्तते तमिळ्नाडु राज्ये राज्य सर्वकार मद्य वितरण टैक्स मास संघस्य खण्डविक्रय मद्यशालाः परितः वर्तमानाः 40 लघुभक्षण मद्यशालाः स्थगयितुं मुख्यमंत्री श्री जोसेफ विजय महोदयः निर्णयः कृतवान् अस्ति बार् स्थापनानां कालावधिः जून् मासस्य अन्तिमे दिने समाप्ते सति एव एषः निर्णयः सः करोति नूतन दर्गास् आहूय ततः परं बार् सम्मतपत्रं दातव्यमिति नूतननिर्णयः सर्वकारः करोति तमिळ्नाडु सर्वकारस्य पूर्णनियन्त्रणे वर्तमानस्य सार्वजनीनसङ्घः टास्माक् एव राज्ये मद्यस्य बहुश अल्पश विक्रयः नियन्त्रयति टास्माक् मद्यशालायाः परितः वर्तमानः बार् देशादेव जनाः भोज्यपानीयानि सम्पादयन्ति ईदृश बार् स्थापनानि एव स्थगयितुं श्री विजय महोदयस्य सर्वकारः निर्देशः कृतः अस्ति धन्यवादः।